ते विष्णुं नमामि श्रियवत च भुवं ब्रह्मवायु च वन्दे गायत्रीं भारतीं तामपि गरुडमनन्तं भजे रुद्रदेवं देवीं वन्दे सुपर्णीं महिपतिदयितां वारुणीमप्यमान्ताम् इन्द्रादीन् काममुख्यानपि सकलसुरान् तद्गुरून् मद्गुरूंश्च। अमेरिकादेशस्य क्यालिफोर्निया राज्ये सानोस् मध्ये संस्कृतभारतीसंस्थायाः 20 उत्सवे अस्माकम् उपस्थितिः आसीत्। अत्र संस्कृतकार्यक्रमाः बहुविशेषरूपेण प्रचलन्ति। अखिल अमेरिकामध्ये 30 स्थलेषु बहुविशेषरूपेण संस्कृतप्रचारः भवति। तत्सर्वं दृष्ट्वा महान् सन्तोषः सञ्जातः। संस्कृतभाषाप्रचारेण न केवलं भाषाप्रचारः परन्तु संस्कृतिप्रचारश्च। यथा भाषा तथा कल्चर्, यथा कल्चर् तथा भाषा। भाषाधारेण संस्कृतिः वर्तते, संस्कृतिम् अवलम्ब्य भाषा वर्तते। अतः संस्कृतिभाषयोः परस्परम् अन्योन्यसम्बन्धः वर्तते। अतः भाषाप्रचारेण न केवलं संस्कृतप्रचारः प्रभवति परन्तु भारतीयसंस्कृतेः प्रचारश्च भवति। अतः संस्कृतभाषाप्रचारः अत्यन्तं श्लाघनीयः। तादृशसंस्कृतप्रचारार्थं संस्कृतभारतीसंस्था 20 वर्षेभ्यः बहु व्यापकरूपेण कार्यं करोति इति अत्यन्तं मुदावहम्। अतः तादृशसंस्थायाम् अभिमानेन संस्थायाः वेब्सैट् मध्ये अस्माकम् आशीर्वचनं दातुं महान् सन्तोषः। इदानीं वयं संस्कृतभाषायां भगवद्गीताविषये किञ्चित् वदामः। संस्कृतग्रन्थेषु अत्यन्तमेरुग्रन्थः भगवद्गीता। भारतं सर्वशास्त्रेषु भारते गीतिकावरा विष्णोः सहस्रनामापि ज्ञेयं पाठ्यञ्च तद्वयम् इति सर्वैः अङ्गीकृतः अयं विषयः। सर्वशास्त्रेषु महाभारतं श्रेष्ठं। महाभारते भगवद्गीता विष्णुसहस्रनाम अति श्रेष्ठः भागः। अतः भगवद्गीता संस्कृतसाहित्ये अत्यन्तश्रेष्ठग्रन्थः, भगवन्निर्मितः। अतः तत्सदृशः कोऽपि नास्ति। यदि वर्तते तर्हि सा गीतैव। अतः भगवद्गीता किञ्चिदधीता इति श्रीशङ्कराचार्यैः गीतायाः महत्त्वं स्फुटम् उक्तं। श्रीमध्वाचार्यैः वैष्णवं कृष्णगीता च ज्ञेयं पाठ्यञ्च तद्वयम् इति उद्घोषणं कृतं। यदि मनुष्यः जीवमानः वर्तते तस्य जीवनस्य सार्थक्यार्थं किञ्चित् भगवद्गीताध्ययनं यदि क्रियते तदेव सार्थक्यं। विना भगवद्गीताध्ययनं यः मृतः भवति सः जीवित एव नासीत्। अतः भगवद्गीता अध्ययनं सर्वप्राणिभिः सर्वमनुष्यैः कर्तव्यं। तादृशसार्थक्यं जीवनस्य गीताध्ययनेन भवति इति सर्व आचार्याणाम् आशयः। अतः भगवद्गीताविषये किञ्चित् वदामः। संस्कृतस्य प्रचारार्थं, गीतासन्देशस्य च प्रचारार्थं, भगवतः श्रीकृष्णस्य सन्देशस्य प्रचारार्थं भगवद्गीताविषयं किञ्चित् कालम् अनुसन्दधामः। भगवद्गीतायाः मुख्यः सन्देशः कः इति प्रश्ने जाते श्रीमध्वाचार्याः एकस्यां पङ्क्तौ सङ्ग्रहं कृतवन्तः। स्वविहितवृत्त्या भक्त्या भगवदाराधनमेव परमो धर्मः इति गीतातात्पर्ये। श्रीकृष्णस्य सन्देशस्य सारः सर्वोऽपि जनः स्वस्वकर्तव्ये निरतः भवेत् इति। तदानीमेव सार्थक्यम्। मोक्षः न केवलम् अर्चकाणामेव परन्तु सर्वेषामपि वर्तते। न केवलं ब्राह्मणानां, न केवलं पण्डितानां,
न केवलं ज्ञानिनां परन्तु सर्वप्राणिनामपि मोक्षः वर्तते। तादृशमोक्षार्थं विविधमार्गाः सन्ति। तत्र पूजादिकं यज्ञयागादिकम् अन्यतमः। अन्ते तावत् श्रेष्ठः मार्गः स्वकर्तव्याचरणमेव। स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः। श्रीकृष्णोऽपि अर्जुनस्य युद्धं कुरु इति नोक्तवान्, परन्तु कर्तव्यं कुरु इति उक्तवान्। अर्जुनविषये युद्धमेव कर्तव्यम् इति तत्र युद्धकरणं, परन्तु कृष्णस्य सन्देशः युद्धसन्देशः न, परन्तु कर्तव्यसन्देशः। क्षत्रियः युद्धं करोतु, ब्राह्मणः ज्ञानप्रसारं करोतु, तत्तत् कर्तव्यानुसारेण तेषां मोक्षः भवति। अतः अयं सन्देशः अत्यन्तं श्रेष्ठः। न केवलं मोक्षार्थं परन्तु लोके सर्वव्यवस्थापनार्थमपि अयमेव सन्देशः मुख्यः। यदि कश्चन कार्यक्रमः सफलः भवेत्, कथं भवति? सर्व टीम् यत् वर्तते सर्वोपि जनः स्वस्वकार्यं यदि करोति तर्हि फङ्क्षन् सक्सेस् भवति। यः तत्र स्वागतार्थं नियुक्तः सः स्वागतं कुर्यात्, यः फोटो स्वीकारार्थं वीडियो स्वीकारार्थं नियुक्तः सः तत् कार्यं सम्यक् करोतु, यः पाकार्थं नियुक्तः सः पाकं सम्यक् करोतु, यः स्वच्छतार्थं क्लीन् कर्तुं नियुक्तः सः क्लीन् करोतु। यदि स्वस्वकार्यं न करोति, सर्वोपि जनः वीडियो मध्ये फोटो मध्ये एव स्थितः भवति, पाकं न भवति, पाकः न भवति, क्लीन् न भवति, स्वच्छता न भवति, स्वागतकर्तुं यः कोऽपि नास्ति, कार्यक्रमः विफलः भवति। अतः सर्वकार्यक्रमसाफल्यार्थं यशोर्थं सर्वोपि जनः स्वस्वकार्यं करोतु, न तु अन्यस्य कार्यम्। एवमेव आफीस् मध्ये आफीस् यशस् प्राप्त्यर्थं स्वस्वकार्यं सर्वं करोतु, अन्यकार्यं न करोतु। तदेव कृष्णः स्वधर्मे निधनं श्रेयः परधर्मो भयावहः। पूजादिकं श्रेष्ठं, परन्तु यदि सैनिकः युद्धसमये अहं पूजां करोमि इति स्थितः भवति, किं भवति? सैनिकस्य घण्टावादनं पूजादिकं विना युद्धमेव पूजा, अर्चकस्य पूजैव पूजा। अतः मुख्यः सन्देशः स्वस्वकार्यमेव सर्वैः कर्तव्यम् इति। तदेव अत्यन्तसाररूपेण गीतायां कृष्णः वदति। सर्वत्र कृष्णस्य सन्देशः अयमेव, स्वस्वकार्यं सर्वोपि करोतु इति। अतः कृष्णसन्देशः न केवलं मोक्षार्थं परन्तु लोके अपि अत्यन्तम् आवश्यकः। लोकव्यवस्थापनार्थमपि भगवद्गीतासन्देशे एव ग्राह्यः। अत एव भगवद्गीता इदानीन्तनसमये न केवलं वेदान्तत्वेन स्वीकृता, परन्तु मेनेज्मेण्ट् विषये सर्वकार्यार्थं भगवद्गीतासन्देशः स्वीकृतः वर्तते। गीतासन्देशः सार्वकालिकः, त्रैकालिकः, सार्वजनिकः, सर्वेषामपि सन्देशः आवश्यकः। यः गीताध्ययनं न करोति सः भ्रान्तः भवति, किं वा जल्पति। परन्तु सम्यक् गीताध्ययनं कर्तुं सम्यक् संस्कृतज्ञानम् आवश्यकम्। अतः संस्कृतज्ञानेन गीताज्ञानं भवति, गीताज्ञानेन मोक्षः भवति, गीताज्ञानेन लोकव्यवस्था भवति, सर्वेषामपि सुखं भवति। अतः भगवद्गीता अत्यन्तं श्रेष्ठा इति सर्वैः आचार्यैः किञ्चिदपि गीतासन्देशः ज्ञातव्यः इति सन्देशः दत्तः। तदनुसारेण ये संस्कृतज्ञाः ते सर्वे भगवद्गीताविषयेपि प्रवृत्तिं कुर्वन्तु, गीतासन्देशं प्राप्नुवन्तु, तद्वारा
भगवतः श्रीकृष्णस्य अनुग्रहं महान्तं स्वीकुर्वन्तु इति वयम् आशास्य पुनः संस्कृतभारतीसंस्थायाः अभिनन्दनं कृत्वा विरमामः। संस्कृतभारतीसंस्थया साकं संस्कृतप्रचारार्थम् अस्माकम् उडुपि श्रीपुत्तिकमठोपि अत्यन्तम् उत्सुकतया प्रवृत्तः वर्तते। तदर्थमेव अस्माभिः जगति बहुस्थलेषु श्रीकृष्णवृन्दावन नाम्ना मन्दिरादिकं निर्माय तत्र गीताप्रचारद्वारा संस्कृतप्रचारोपि क्रियमाणः वर्तते। स्यानोजे मध्ये अस्माकं श्रीकृष्णवृन्दावनक्षेत्रे संस्कृतप्रचारार्थं विशेषप्रोत्साहश्च क्रियते। अन्यत्र च ह्यूस्टन् मध्ये, फीनिक्स् मध्ये, लास् एञ्जलस् मध्ये, एवं न्यूजर्सी मध्ये, टोरेण्टो, लण्डन्, मेल्बोर्न् इत्यादि अस्माकं संस्थासु श्रीकृष्णवृन्दावनमन्दिरेषु संस्कृतप्रचारार्थं विशेषप्रोत्साहः दीयते इति सूचयित्वम् अपि वयम् अत्यन्तम् उत्सुकाः, सन्तुष्टाः। संस्कृतभाषा विश्वभाषा भवति इति अस्माकम् आशयः।